ॐ सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसेरुहेक्षणम् सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम् अथ भाद्रपद शुक्ल एकादशी हरि परिवर्तनी एकादशी महात्म्यम् युधिष्ठिर उवाच नभस्यस्य शिते पक्षे किं नामैकादशी भवेत् को देवः को विधिस्तस्य किं पुण्यं च वदस्व नः श्रीकृष्ण उवाच कथयामि महापुण्ड्यां स्वर्गमोक्षप्रदायिनीं वामनैकादशीं राजन् सर्वपापहरां परां इमामेव जयन्त्याख्यां प्राहुरेकादशीं नृप तस्या श्रवणमात्रेण सर्वपापक्षयो भवेत् वह जपेयफलं प्रोक्तं नातः परतरं नृणां पापिनां पापशमनं जयन्ति व्रतमुत्तमं नातः परतरा राजन् न वै मोक्षप्रदायिनी एतस्मात् कारणाद् राजन् कर्तव्या गतिमीच्छता वैष्णवैर्मम भक्तैस्तु मनुजैर्मत्परायणे मभस्ते वामनो यैस्तु पूजितस्तैर्जगत्त्रयं पूजितं नात्र सन्देहस्ते यान्ति हरिसन्निधिं वामनः पूजितो येन कमलै कमले क्षणः नभस्यस्य सिते पक्षे जयन्ते एकादशी दिनं तेनार्चितं जगत् सर्वं त्रयो देवा सनातना एतस्मात् कारणाद् राजन् कर्तव्यो हरिवासरः अस्मिन् कृते न कर्तव्यम् किञ्चिदस्ति जगत्त्रये अस्यां प्रसुप्तो भगवान् नित्यङ्गपरिवर्तनं तस्मादेनां जनाः सर्वे वदन्ति परिवर्तिनीं युधिष्ठिर उवाच संशयोऽस्ति महान् मह्यं श्रूयतां तं जनार्दन कथं सुप्तोऽसि देवेश कथं यास्यङ्गवर्तनं किमर्थं देवदेवेश बलिर्बद्धस्त्वया सुरः सन्तुष्टा पृथिवी देव किमकुर्वन् जनार्दन को विधि किं व्रतं चैव चातुर्मास्यमुपासतां त्वयि सुप्ते जगन्नाथ किं कुर्वन्ति जना प्रभो एतद्विस्तरतो ब्रूहि संशयं हर मे प्रभो श्रीकृष्ण उवाच श्रूयतां राजशार्दूल कथां पापहरां शुभां श्रूयतां राजशार्दूल कथां पापहरां परां बलिर्वै दानव पूर्वम् आसीत् त्रेतायुगे नृप अपूजयच्च मां नित्यं मद्भक्तो मत्परायणः जपैस्तु विविधैः सूक्तैर्यजते मां सनित्यशः द्विजानां पूजको नित्यं यज्ञकर्मकृताशयः
परं त्वेन्द्रकृतद्वेषी देवलोकमजी जयत् मद्दत्तमिन्द्रलोकं वै जितं तेन महात्मना विलोक्य च ततः सर्वे देवा संहृत्य मन्त्रयन् सर्वैर्मिलित्वा गन्तव्यं देवं विज्ञापितुं प्रभुं ततश्च देवऋषिभिः साकमिन्द्रो गतः प्रभुं शिरसा यवनिं गत्वा स्तुत इन्द्रेण सूक्तिभिः गुरुणा निर्जरैः सार्धं बहुधा पूजितो ह्यहं ततो वामनरूपेण ह्यवतीर्णश्च पञ्चमे अत्युग्ररूपेण तदा सर्वब्रह्माण्डरूपिणा बालकेन जितसो वै सत्यमालम्ब्यतस्थिवान् युधिष्ठिर उवाच त्वया वामनरूपेण सोऽसुरश्चज्जित कथम् एतत् कथय देवेश मह्यं भक्ताय विस्तरात् श्रीकृष्ण उवाच मया बालेन सबले प्रार्थितो बटुरूपिणा पदत्रयमितां भूमिं देहि मे भुवनत्रयं दत्तं भवति ते राजन् नात्र कार्याविचारणा इत्युक्तश्च मया राजा दत्तवां स्त्रिपदाम्भुवं सङ्कल्पमात्राद् बभृदे देहस्तैविक्रमपरं भूर्लोके तु कृतौ पादौ भुवर्लोके तु जानुनी स्वर्लोके तु कटिम्न्यस्य महलोके तथोदरं जनलोके तु हृदयं तपोलोके च कण्ठकं सत्यलोके मुखं स्थाप्य उत्तमाङ्गं तथोर्ध्वतः चन्द्रसूर्यग्रहाश्चैव भगणो योगसंयुतः सेन्द्राश्चैव तथा देवा नागाशेषादय परे स्तुवन्तो वेदसम्भूतै सूक्तैश्च विविधैस्तु मां करे गृहीत्वा तु बली मब्रुवं वचनं तदा एकेन पूरिता पृथ्वी द्वितीयेन त्रिभिष्टपम् तृतीयस्य तु पादस्य स्थानं देहि मम नघ एव मुक्ते मया सोऽपि मस्तकं दत्तवान् बलिः ततो वै मस्तकेकं पदं दत्तं मया तदा क्षिप्तो रसातले राजन् दानवो मम पूजकः विनयावनतं दृष्ट्वा प्रसन्नोऽस्मि जनार्दनः वले वसामि सततं सन्निधौ तव मानद इत्यवोचं महाभागं बलिं वैरोचनं तदा नभस्य शुक्लपक्षे तु परिवर्तिनिवासरे ममैका तत्र मूर्तिश्च बलिमाश्रित्य तिष्ठति द्वितीया शेषपृष्ठे वै क्षीराब्धौ सागरोत्तमे सुप्यते च ऋषिकेशो यावच्चायाति कार्तिकी तावद् भवति तत् पुण्यम् सर्वपुण्डोत्तमोत्तमम् एतस्मात् कारणाद् राजन् कर्तव्या च प्रयत्नतः
एकादशी वहा पुण्य पवित्रा पापहारिणी एकादशी महापुण्य पवित्रा पापहारिणी अस्यां प्रसुप्तो भगवान् इत्यंग परिवर्तनम् एतस्यां पूजयेत् देवं त्रैलोक्यस्य पितामहं दधिदानं प्रकर्तव्यं रौप्यतण्डुलसंयुतं रात्रौ जागरणं कृत्वा मुक्तो भवति मानवः एवं यः कुरुते राजन्नेकादश्यां व्रतं शुभम् सर्वपापहरं चैव भुक्तिमुक्तिप्रदायकं सदैव लोकं सम्प्राप्य भ्राजते चन्द्रमा यथा तावत् स भ्राजते तत्र यावच्चन्द्रदिवाकरो शृणुयाच्चैव यो मर्त्य कथां पापहरां पराम् अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः शृणुयाच्चैव यो मर्त्य कथां पापहरां पराम् अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः जय जय श्री भविष्योत्तर पुराणे श्री कृष्णार्जुन संवादे भाद्रपद शुक्ल पक्ष परिवर्तिनी नामैकादशी महात्म्यम संपूर्णम। हवस्त दर्शक महानुभावहरु, हरि परिवर्तिनी एकादशी को संस्कृत महात्म्य सहित आज को यह श्रृंखलालाई हामी समापन गर्न गइराखेका छौं। दर्शक महानुभावहरु, हजुरहरुका सल्लाह सुझाव अनि प्रतिक्रियाको अपेक्षा गर्दै अर्को श्रृंखलामा पुनः भेट हुने वाचा गर्दै आजका लागि बिदा दिनुहोस्। नमस्कार। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।